इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। अद्य सर्वकारेण 20-30-31 इति वर्षपर्यन्तम् अटल पेंशन योजनायाः अनुवर्तनं प्रचार विकासकार्याणां कृते वित्तपोषणस्य विस्तारः स्वीकृतः। असंगठितक्षेत्रस्य कर्मचारिभ्यः वृद्धावस्थायाम् आयस्य सुरक्षां प्रदातुं 15-2000 मई मासे योजनेयं समारब्धा आसीत्। अद्य नवदेहल्यां प्रधानमन्त्रिणः नरेन्द्रमोदीवर्यस्य आध्यक्ष्ये आयोजितायां वरिष्ठमन्त्रिसभायां निर्णयोऽयं कृतः। एषा योजना अभिदातॄणां योगदानाधारेण 60 वयसः अनन्तरं प्रतिमासं 1000तः 5000 पर्यन्तं निश्चितं न्यूनतमं निवृत्तिवेतनं प्रदीयते। अद्यावधि अस्याः योजनायाः अन्तर्गतं 1.5 कोटितोऽधिकाः अभिदातारः नामाङ्किताः सन्ति। योजनैषा देशस्य समावेशी सामाजिक सुरक्षा संरचनायाः आधारशिला अस्ति इति सिध्यते। विदेश कार्यमन्त्री डॉ एस जयशंकरः अवदत् यत् राष्ट्रैः सह बद्धप्रतिसन्धि विशेषतः आतंकवादस्य निवारणे सहयोगः पूर्वकालाद् अधिकः आवश्यकः अस्ति। डॉ जयशंकरः अद्य नवदेहल्यां स्पेन देशस्य समकक्षीयेण जोस मैनुएल अल्वारेस ब्यूनो इत्यनेन सह वार्तालापस्य आरम्भे उक्तवान् यत् भारत स्पेन देशौ आतंकवाद पीडितौ स्तः इति। सः अधोरेखितवान् यत् वैश्विक व्यवस्थायां गहन परिवर्तनं प्रचलति। विश्वञ्च भयोत्पादकेति विषये शून्यं सहिष्णुतां स्वीकर्तुम् अर्हतीति डॉ जयशंकरः अवदत् यत् अग्रिमे मासे नवदेहल्याम् आर्टिफिशियल इंटेलिजेंस इत्युक्ते AI इम्पैक्ट समिट 2026 इत्यस्य आतिथ्यं भारतं करिष्यति। सः उक्तवान् यत् AI इति विषये भारतस्य दृष्टिकोणः मानवकेन्द्रितः, सर्वसमावेशकः, उत्तरदायी नैतिकमूल्येषु केन्द्रितश्च अस्ति। सहैव हि निकटतया यूरोप देशस्य दृष्टिकोणानुरूपमपि अस्ति। मन्त्री अवदत् यत् अस्मिन् वर्षे भारत स्पेन देशयोः राजनैतिकसम्बन्धस्य 70 वर्षाणि पूर्णानि सन्ति। स्पेन देशश्च यूरोपीय संघे भारतस्य महत्वपूर्णेषु व्यापारसहभागिषु अन्यतमः अस्ति च। मुख्य निर्वाचनायुक्तः ज्ञानेशकुमारः अवदत् मतदानकेन्द्रस्तरीयाः अधिकारिणः देशस्य निर्वाचनलोकतन्त्रस्य आधारस्तम्भाः सन्तीति। कुमारः अद्य नवदेहली नगरे लोकतन्त्रं तथा निर्वाचनप्रबन्धनं 2026 इति विषये भारत अन्ताराष्ट्रिय सम्मेलनं सम्बोधयन् आसीत्। सः अवदत् यत् भारतं लोकतन्त्रस्य जननी अस्ति तथा च प्रत्येकस्य योग्यनिर्वाचकस्य समावेशेन सह शुद्धनिर्वाचकसूचीं निर्वोढुं लोकतन्त्रस्य सुदृढीकरणाय आवश्यकम् अस्ति। त्रिदिवसीये सम्मेलने विश्वस्य 70तोऽधिकानां देशानां प्रतिनिधयः अन्ताराष्ट्रिय प्रतिनिधयः भागं गृह्णन्तः सन्ति। केन्द्रीय मन्त्रिमण्डलेन भारतीय लघु उद्योग विकास वित्तकोषाय 5,000 कोटिरूप्यकाणां इक्विटाख्यं समर्थनं स्वीकृतम्। अद्य प्रातः प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां सभया अयं निर्णयः कृतः। अनेन कार्येण प्रायः पादोन 26 लक्षसंख्यकेभ्यः मध्यम लघुद्योगिभ्यः आर्थिकलाभाः प्रदास्यन्ते। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय इलेक्ट्रॉनिक्स अथ सूचना तन्त्रज्ञानमन्त्री अश्विनी वैष्णवः अवदत् यत् AI इत्यस्य विनियमने न केवलं स्वतन्त्रनियमानामनुपालनं स्यात् अपितु टेक्नो लीगल इति पद्धत्याः अनुसरणमपि कर्तव्यम्। सः ह्यः दावोसनगरे विश्व आर्थिकमञ्चे भाषणं कुर्वन् एतदुक्तवान् यत् पक्षपातः, गहनमिथ्याचारेत्यादीनां सङ्कटानां निवारणार्थं दृढतान्त्रिकसाधनानाम् आवश्यकतायाः विषये अवधानं दातव्यमिति। सः इत्यपि अवदत् यत्
भारतं पक्षपातं न्यूनीकर्तुं विश्वसनीयं गहनं मिथ्या अभिज्ञानं समर्थयितुं तथा च AI मॉडल्स इत्यस्य प्रयोगात् पूर्वं समुचितम् अज्ञानं सुनिश्चितं कर्तुं प्रौद्योगिकी विकासयतीति। अत्रान्तरे श्रीवैष्णवः दावोस नगरे विश्व आर्थिक मञ्चस्य पार्श्वे IBM संस्थायाः CEO इति अरविन्द कृष्णम् अथ च मेटा संस्थायाः मुख्य वैश्विक कार्याधिकारी जोयल कैप्लॉन इत्येतमपि मिलितवान्। सामाजिक प्रसारमाध्यमे मन्त्री अवदत् यत् विश्वदृष्ट्या भारतं वैश्विक नवान्वेषणस्य प्रमुख चालकरूपेण अस्तीति। 77तमः गणतन्त्रदिवसः आसन्नः अस्ति। नवदेहलीनगरस्य कर्तव्यपथे गणतन्त्रदिवसोत्सवस्य सज्जताः पूर्णतया प्रचलन्ति। विभिन्नक्षेत्राणां प्रायः 10,000 जनाः विशेष अतिथिरूपेण परेड इत्यस्य साक्षिणः भविष्यन्ति। परेड इत्याख्येऽस्मिन् पथसञ्चलनेऽस्मिन् देशस्य संस्कृतिः, तस्य सैन्यशक्तिः, तस्य प्रसिद्धपरम्परायाः च अद्वितीयं मिश्रणं प्रदर्शयिष्यते। रशिया देशस्य विदेशमन्त्री सर्गी लैव्रोव इत्येषः उक्तवान् यत् ग्रीनलैंड देशः डेनमार्क देशस्य स्वाभाविकः भागः नास्तीति। एतत् संयुक्तराष्ट्रसङ्घस्य शासनपत्रस्य भावस्य उल्लङ्घनं कुर्वन् उपनिवेशवादस्य परम्परा अस्तीति च। ह्यः वार्तालापप्रसङ्गे सम्मेलने भाषमाणः लैव्रोवः अवदत् यत् ग्रीनलैंड इतीदम् ऐतिहासिकरूपेण नॉर्वे डेनमार्क देशयोः उपनिवेशः आसीत्। 20 शताब्द्याः मध्यभागे एव डेनमार्क देशस्य सम्बद्धप्रदेशः अभवत्। श्री लैव्रोवः ट्रम्पस्य विचारं दृढतया निराकृतवान् यत् अमेरिका देशस्य राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यनेन ग्रीनलैंड देशस्य अधिकारग्रहणस्य प्रयासः उत्तर अटलाण्टिक सन्धि संघटनस्य कृते गभीर संकटञ्च सूचयतीति। मानव अंतरिक्षयानस्य इतिहासे अत्यन्त निपुणतमासु अंतरिक्षयात्रिकासु अन्यतमा सुनीता विलियम्स इत्येषा 27 वर्षेभ्योऽपि अधिककालस्य उत्कृष्टजीवनवृत्तेः अनन्तरं नासा इत्याख्यया अमेरिकीय अंतरिक्ष संस्थायाः सेवानिवृत्तिं प्राप्नोत्। अन्ते प्रियाः श्रोतारः, क्रीडावार्ताः। तत्र क्रिकेट क्रीडा। पुरुष क्रिकेट क्रीडायाम् अद्य नागपुरे पञ्चक्रीडाशृङ्खलायाः प्रथमायां T20 क्रीडायां भारतं न्यूजीलैंड देशेन सह क्रीडति। क्रीडा सायं 7 वादने आरप्स्यते। अग्रिमे मासे निर्धारितस्य पुरुषाणां T20 विश्वकप इति क्रीडायाः सञ्जातायाः भागरूपेण सूर्यकुमार यादवस्य नेतृत्वे भारतीयदलाय एषा महत्वपूर्ण शृङ्खला अस्ति इति मन्यते। अन्ते मुख्यवार्ताः पुनरेकवारम्। केन्द्रेण 31-31-2000 अटल पेंशन योजनायाः अनुवर्तनं स्वीकृतम्। सहैव हि स्मॉल इंडस्ट्रीज डेवलपमेंट बैंक ऑफ इंडिया इत्यत्र 5,000 कोटि रूप्यकाणां निवेशस्य निर्णयः अपि कृतः। विदेशमन्त्री डॉक्टर एस जयशंकरः नवदेहली नगरे स्पेन देशस्य समकक्षीयेण इत्युक्ते विदेशमन्त्रिणा जोस मैनुअल अल्वारेस ब्यूनो इत्यनेन सह मिलितवान्। आतंकवादेति विषये वैश्विक शून्य सहिष्णुतायाः आवाहनं च सः अकरोत्। नवदेहली नगरे लोकतन्त्र निर्वाचनयोः व्यवस्थापनमिति विषये भारत अन्ताराष्ट्रिय सम्मेलनं 2026 इत्यस्य शुभारम्भः अभवत्। मुख्य निर्वाचनायुक्तश्च ज्ञानेश कुमारः भारतस्य प्राचीन लोकतान्त्रिक व्यवस्थां प्रकाशितवान्। भारतीय मूलीया अंतरिक्ष यात्रिका सुनीता विलियम्स इत्येषा 27 वर्षाणाम् उल्लेखनीय सेवायाः अनन्तरं नासा इत्याख्यायाः संस्थायाः सेवानिवृत्तिं प्राप्नोत्। अपि च पुरुष क्रिकेट क्रीडायां भारत न्यूजीलैंड देशयोर्मध्ये 5 T20 इति अन्ताराष्ट्रिय क्रीडा शृङ्खला अद्य